यावत् वयं पठितवन्तः स्मः ततः अग्रे चलिष्यामः। भवतां सर्वेषामपि अद्यतनकक्षायां स्वागतमस्ति। सरस्वती वन्दनां कुर्मः। कोऽपि कर्तुं शक्नोति चेत् कुर्यात्। महोदय करोतु। किं महोदय? सरस्वती वन्दनाम् आम् अहं करोमि। अस्तु करोतु। जय जय हे भगवती किं महोदय? न किमपि करोतु डॉक्टर करोतु। विदुषी धर्माची चिंता करायची करोतु करोतु। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः तव चरणौ प्रणमामः हरि शरणं ते गच्छामः शरण्या त्रिभुवन धन्या सुरमुनि वन्दित चरणा नवरस मधुरा कविता मुखरा स्मितरुचि रुचिरा वर्णा आसीना भव मानसहन्ते कुन्ददुःखिन शशिधवले हरजटां कुरु बुद्धिविकासं चित्तपङ्कजरुचिविमले ललितकलामयि ज्ञानविभामयि वीणा पुस्तकधारिणि वीणा पुस्तकधारिणि मतिरास्तां नो तव पदकमले वैकुण्ठा विस्हारिणि वैकुण्ठा विस्हारिणि जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः तव चरणौ प्रणमामः। धन्यवादः महोदय। स्वागतं। तर्हि गतदिवसे वयं नाम उपपदविभक्तिविषये पठितवन्तः स्मः न? मन्ये इतः एव आरम्भः करणीयः आसीत् न? नमः स्वस्ति इत्यादिकं तु बोधितवान् आसम् न? अथवा जातम् आसीत् एतावत्? अग्रे पश्यामि चेत् ज्ञानं भविष्यति। पुरतः पृष्ठतः मन्ये जातम् आसीत् न? एतदेव चलति स्म। तथापि चलतु एकवारं किञ्चित् अहं पुनः बोधयामि। पद सान्निध्यमात्रेण उपपद विभक्तिः प्रवर्तते। बहिः आरभ्य पूर्वं परम् आरात् ऋते अधीते इत्यादीनां वियोगे अत्र पंचमी विभक्तिः भवति। यत्र बहिः भवति, यत्र आरभ्य भवति, यत्र पूर्वं भवति, यत्र परं भवति, यत्र आरात् भवति, यत्र ऋते भवति, यत्र अधीते भवति। यथा उदाहरणम् अपि अस्ति, उपाध्यायात् अधीते। रक्षति बिभेति इत्युपपदानां योगे पंचमी विभक्तिः भवति। कथम् इति पश्यामः। यथा भवनं बहिः, बहिः अस्ति, यतः बहिः योगे अत्र बहिः योगे पंचमी। तर्हि भवनं भवनात्, भवनात् बहिः वृक्षौ स्तः। सोमवासरः, सोमवासरात् आरभ्य कक्षा प्रारप्स्यते। पुत्रः अत्र माता अस्ति न, अधीते भवेत्, मन्ये पठति न।
पुत्रः मातुः अधीते। पठति योगे तु नाम सामान्यमेव यत्किमपि प्रयोक्तुं शक्नुमः वाक्यानुगुणं, किन्तु अधीते अस्ति तदा पञ्चमी विभक्तिः भवति। रक्षति, पिता दुर्जन संसर्गात् पुत्रं रक्षति। बिभेति, वटुः गुरोः बिभेति। त्वं कस्मात् बिभेषि, सः। अत्र पञ्चमी विभक्तौ किं भविष्यति? त्वत्, त्वत् विना न गच्छति, सः त्वत् विना न गच्छति। नाम एतेषाम् उपपदानां योगे षष्ठी पञ्चमी विभक्तिः भवति। तर्हि एकवारं वाक्यं वदामः। कः वक्तुम् इच्छति? हस्तम् उत्थापयेत्। आराधने वदतु। विना अहं गतवान्। किम्? आराधनायाः विना न? अस्तु। आराधनया विना गतवान्। अत्र विना तु जातम् अस्ति भोः, अत्र पञ्चमी विभक्तिः चलति। बहिः गतवान्। वदामि। आम्। आदित्यात् माता आदित्यात् मां रक्षति। आदित्यात् मां रक्षति। अस्तु, शोभनं। ऋषिराज। ऋषिराज। विदुषी महोदय। आं महोदय भ्राता। सोमवासरात् आरभ्य कक्षा प्राप्स्यते। सोमवासरात् आरभ्य, सम्यक्, उत्तमम्। धन्यवाद महोदय। शिक्षा नायक महोदय। बालकः सर्पात् बिभेति। बालकः सर्पात् बिभेति, सम्यक्, शोभनम्। धापू चौधरी। आं महोदय। मूषकः विडालात् बिभेति। मूषकः बिडालात् बिभेति, सम्यक्। अन्यः कश्चित्? मृडालिनी महोदय। अभिलाषा महोदय। बालकः श्वानात् बिभेति। बालकः श्वानात् बिभेति, सम्यक्। विशाल झा, भवान् वाक्यं वदतु। भवान् कस्मात् बिभेति? विशालः वदतु वाक्यम्। सोमवासरात् आरभ्य कक्षा प्रारप्स्यते। एका आगच्छन्ती आसीत्, अहं कर्तनं कृतवान्। सोमवासरात् आरभ्य कक्षा प्रारप्स्यते। अस्तु, अत्र पश्यन्तु। पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि, अधः न? यथा मण्डूकस्य उपरि मण्डूकः अस्ति, मण्डूकस्य अधः मण्डूकः अस्ति। अत्र सर्वत्रापि पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि, अधः योगे अपि षष्ठी विभक्तिः भवति।
अंतः योगे, बहि योगे पंचमी, अंतः योगे षष्ठी। यथा गृहस्य अंतः, न गृहात् अंतः न भवति, गृहस्य अंतः। बहि योगे गृहात् बहिः, न यतो बहिः अस्ति ततः नाम पृथक्करणं भवति। तर्हि यत्र पृथक्करणं भवति तत्र सर्वत्रापि भवति षष्ठी विभक्तिः। वाक्यं पश्यामः। विद्यालयः, विद्यालयस्य पुरतः मम मातुलस्य गृहं वर्तते। एवमेव अत्र वाक्यानि भवितुं शक्नुवन्ति। विद्यालयस्य पुरतः क्रीडाङ्गणम् अस्ति। आम्, सम्यक्, शोभनम्। आराधने महोदय, विद्यालयस्य पृष्ठतः मम गृहम् अस्ति। प्रसन्न सम्यक्। अन्यः कश्चित्? दापु चौधरी। आम् महोदय। वदतु, भवती एव वदतु। मम गृहस्य पुरतः मन्दिरम् अस्ति। सम्यक्। विदुषी महोदय। आम् महोदय, भ्राता। वृक्षस्य पुरतः मम गृहम् अस्ति। सम्यक्। वृक्षस्य पुरतः मम गृहम् अस्ति। वृक्षस्य उपरि खगाः सन्ति। डॉक्टर धापु चौधरी। वृक्षस्य उपरि सम्यक्, भवत्याः वाक्यं सम्यक्। मन्दिरस्य पुरतः जनाः सन्ति। शिखा जैन। रामः दशरथस्य पुत्रः अस्ति। रामः दशरथस्य पुत्रः अस्ति। अत्र तु सामान्यं वाक्यम् अभवत् भो। नाम सामान्यरूपेण षष्ठी अस्ति न। अत्र किमस्ति? पुरतः, पृष्ठतः, उपरि, दक्षिणतः, वामतः, अधः एतेषाम् उपपदानां योगे षष्ठी विभक्तिः भवति, अन्तः न। तर्हि एतत् संयोज्य वाक्यं वदतु। पार्वती महोदय। पार्वती पांडे। मम गृहस्य पुरतः रक्षा अस्ति। सम्यक्, शोभनम्। विशाल झा। नाम यावत् वाक्यानि न वदिष्यन्ति। उभयतः अपि अस्ति न? न, उभयतः योगे द्वितीया। उभयतः, सर्वतः, परितः, अभितः, परितः, समया, निक्षा, तथा च उभयतः न सर्वतः योगे द्वितीया विभक्ति। विदुषी महोदय। आम् महोदय, भ्राता। रामस्य वामतः सीता माता अस्ति। रामस्य वामतः सीता माता अस्ति। सम्यक्, शोभनम्। भवती महोदय वदतु अथवा भ्राता एव वदतु। एकमेव पर्याप्तमस्ति। चलतु। नाम एतेषाम् उपपदानां योगे। शिखा जैन जी, म्यूट करोतु। पुत्री पितरि स्निह्यति। स्निह्यति नाम विश्वसिति, स्निह्यति यस्मिन् स्नेहः, यस्मिन् विश्वासः, यस्मिन् आदरः, यस्मिन् प्रीतिः न
स्नेहः भवेत् कस्मिन्नपि, प्रीतिः भवेत्, आदरः भवेत्, विश्वासः भवेत् तत्र, अथवा कश्चित् निपुणः अस्ति कस्मिन्नपि न कस्मिन्नपि कार्ये तर्हि निपुणः कुशलः इत्यादीनाम् उपपदानां योगे सप्तमी विभक्तिः भवति। थोड़ा अच्छे से समझा सकते हैं? किम्? यथा विश्वासः अस्ति न, तर्हि पितरि अहं पितरि विश्वसिमि, अहं पितरि विश्वसिमि, पुत्रः मातरि विश्वसिति। यस्मिन् कस्मिन्नपि विश्वासः, यत्र विश्वासः तत्रैव भविष्यति, विश्वासः नास्ति तदा न विश्वासः भवेत्। अथवा स्नेहः, रमेशः अथवा रामः सीतायां स्निह्यति, अथवा सीता रामे स्निह्यति। आदरः, यत्र आदरः भवति तत्रापि सप्तमी विभक्तिः भवति। यत्र प्रीतिः भवति, एवमेव यथा स्निह्यति विश्वसिति तथैव प्रीतिः निपुणः न, अत्र वारं वारं नाम तदेव वक्तव्यस्य आवश्यकता नास्ति। तर्हि कश्चित् अवगतवान् चेत् वाक्यं वदेत्। अवगमनं जातं वा न? विदुषी महोदय। आं भ्राता। रामः लक्ष्मणे विश्वसिति। रामः लक्ष्मणे विश्वसिति। सम्यक्, शोभनम्, उत्तमं वाक्यम्। अनुष्ठा वर्मा महोदय धन्यवाद। अथवा गीता सोलंकी महोदय पूर्वं वदतु। हाँ सर। रामः सीता रामः सीता सीता अस्ति चेत् सीता इत्यस्य सप्तमी विभक्तौ किं भविष्यति? सप्तमी एकवचने। जी जी हाँ सर जी। स्त्रीलिंगे। थोड़ा सोचने के बाद। तर्हि तर्हि तावत् सीतायां चिन्तयतु। न? गीता महोदय वदतु। आं महोदय, नमो नमः। आं नमो नमः। अहं मातरि विश्वसिमि। मातरि विश्वसिति। सम्यक्, शोभनम्। आदित्यः। महोदय। प्रीतिः, महोदय। प्रीतिः इति उपयुज्य वाक्यं वदतु। मात्रे मम प्रीतिः। यथा मम प्रीतिः भ्रातरि अस्ति, अथवा भ्रातरि मम प्रीतिः अस्ति। मम प्रीतिः मातरि अस्ति, मातरि अस्ति। भरतः रामे स्नेह्यति। भरतः रामे स्निह्यति। सम्यक्। ऋषिराजः। भरतः रामेण विश्वसिति। भरतः रामे विश्वसिति। सम्यक्। इदानीं वदिष्यति धापु चौधरी। आं महोदय। ऋषि मंत्रे निपुणः। ऋषि मंत्रे निपुणः। शिखा जैन। रामः युद्ध विद्यायां कुशलः अस्ति। युद्ध विद्यायाम् अथवा युद्धे न, विद्या नापि योजयति चेत् युद्धे निपुणः। युद्धे कुशलः अस्ति। सम्यक्, शोभनम्, उत्तमं वाक्यं भवत्या। अग्रे वदिष्यति पार्वती महोदय।
पार्वती महोदय। अहं पाचने निपुणा अस्मि। निपुणा अस्मि, सम्यक्, शोभनं। शिक्षा नायक। रामः सीतायां विश्वसति। रामः सीतायां विश्वसिति। अन्यः कश्चिदपि भवेत् तत्र। गायिका अहं वदामि वा? आम्। गायिका संवादिनी वादने अपि कुशला अस्ति। गायिका संवादवादने अपि कुशला अस्ति। संवादिनी वादने अपि कुशला अस्ति। संवादिनी किमस्ति? पेटी हार्मोनियम। अस्तु, संवादिनी वादने अपि कुशला अस्ति, सम्यक्, शोभनम्, उत्तमम्। ब्रह्मपाल महोदय। अस्तु, मन्ये बहिः अस्ति विशाल झा। महोदय, शिक्षकः गुणिनी अस्ति। शिक्षकः गुणी अस्ति, भवतु, चिन्ता नास्ति। कस्मिन् तस्य कस्यापि पाठने पठने अथवा चित्रकलायां न गणितशास्त्रे कस्मिन् शास्त्रे अथवा कस्यां विद्यायां न तदपि वदतु। तदा एव तु निपुणस्य उपयोगिता भविष्यति। निपुणः कुशलः सप्तमी तु अस्ति एव न। यथा शिक्षकः पाठने निपुणः अस्ति अथवा दिनेशः गणितशास्त्रे निपुणः अस्ति। महेशः संस्कृते कुशलः अस्ति, निपुणः अस्ति। कुशल अत्र सौन्दगणीय पाचकः पाककले निपुणः अस्ति। पाककलायां निपुणः अस्ति। पाककलायां। तर्हि एतत् गीतमस्ति तावत् मध्ये अहं गायामि, भवन्तः शृण्वन्तु। भारतीयैकता साधकं संस्कृतं, भारतीयत्व संपादकं संस्कृतं, भारतीयैकता साधकं संस्कृतं, भारतीयत्व संपादकं संस्कृतं, ज्ञानपुञ्ज प्रभादर्शकं संस्कृतं, सर्वदानन्दसंदोहदं संस्कृतं, भारतीयैकता साधकं संस्कृतं, भारतीयत्व संपादकं संस्कृतं, विश्वबन्धुत्वविस्तारकं संस्कृतं, सर्वभूतैकताकारकं संस्कृतं, विश्वबन्धुत्वविस्तारकं संस्कृतं, सर्वभूतैकताकारकं संस्कृतं, सर्वतः शान्तिसंस्थापकं संस्कृतं, पंचशील प्रतिष्ठापकं संस्कृतं, भारतीयैकता साधकं संस्कृतं, भारतीयत्व संपादकं संस्कृतं, त्याग संतोष सेवाव्रतं संस्कृतं, विश्वकल्याणनिष्ठायुतं संस्कृतं, ज्ञान विज्ञान सम्मेलनं संस्कृतं, भुक्तिमुक्तिद्वयोद्भावनं संस्कृतं, भारतीयैकता साधकं संस्कृतं,
भारतीयत्वसम्पादकं संस्कृतम्। चलतु। सुभाषितमस्ति तावत् ततः पूर्वम् इतोपि किञ्चित् पठिष्यामः, अनन्तरं वयम् अत्र आगच्छामः सुभाषितं पठितुम्। अत्र लिट् लकारस्य वन्दधातोः रूपाणि अद्य वयं पठिष्यामः। लिट् लकारस्य प्रयोगः कुत्र भवति? कश्चित् वक्तुं शक्नोति, जानाति? भविष्यत्काले। लिट् लकारस्य प्रयोगः भविष्यत्काले भवति। सम्यक्। तर्हि कः रूपं पठिष्यति? शिखा जैन जी पठिष्यति। शिखा जैन। भवान् वन्दिष्यते, भवन्तौ वन्दिष्यते, भवन्तः वन्दिष्यन्ते। अग्रे। त्वं वन्दिष्यसे, युवां वन्दिष्येथे, यूयं वन्दिष्यध्वे। उत्तम पुरुष। अहं वन्दिष्ये, आवां वन्दिष्यावहे, वयं वन्दिष्यामहे। राम राम लातर क्या था कटी रोकेगा अपना व्यक्ति पहलवान है। सम्यक्। अग्रे वदिष्यति विदुषी महोदय। आम्रता लिट् लकार लभ धातु भवति लप्स्यते स्क्रीन् न दृश्यते भ्राता। भवति लप्स्यते, भवत्यौ लप्स्येते, भवत्यः लप्स्यन्ते, त्वं लप्स्यसे, युवां लप्स्येथे, यूयं लप्स्यध्वे। अहं लप्स्ये, आवां लप्स्यावहे, वयं लप्स्यामहे। धन्यवाद भ्राता। अग्रे शिक्षा नायक। आम महोदय। लिट् लकार सेव् धातु। भवान् सेविष्यते, भवन्तौ सेविष्येते, भवन्तः सेविष्यन्ते, त्वं सेविष्यसे, युवां सेविष्येथे, यूयं सेविष्यध्वे। अहं सेविष्ये, आवां सेविष्यावहे, वयं सेविष्यामहे। सम्यक्। पार्वती महोदय। पटलं न दृश्यते। न दृश्यते वा? न दृश्यते। आदौ न दृश्यते। अन्तर्जालीय समस्या स्यात्। हाँ। लिट् लकारः इक्ष। भवान् इक्षिष्यते, भवन्तौ इक्षिष्येते, भवन्तः इक्षिष्यन्ते, त्वं इक्षिष्यसे, युवां स्क्रीन नहीं दिख रहा है। युवां इच्छेसे थे। ईक्षिष्यध्वे। दिख नहीं रहा है। त्वं ईक्षिष्यसे, युवां ईक्षिष्येते, यूयं ईक्षिष्यध्वे। यूयं इच्छेध्वे।
इच्छित यूयम् ईक्षिष्यध्वे। इच्छिष्यध्वे इच्छिष्यध्वे हाँ अहम अहम इच्छिष्ये आवाम इच्छिष्यामहे वयम इच्छिष्यामहे। अत्र हाकिम इति नाम्ना कः अस्ति? हकीम रावत, परिचयं ददातु। महोदय आम् भवती पठतु। महोदय रावत मध्ये मम भ्राता अस्ति, सः उक्तवान् भवान् न श्रुतवान्। किम् उक्तवान्? सः उक्तवान् मम उसके बाद आपने मम भ्राता। अस्तु वदतु, आगच्छति तर्हि। नाम उक्त्वा सूचनां विना किमस्ति? इदानीं कस्मादपि बहवः जनाः आगच्छन्ति, मध्ये मध्ये कक्षायां विघ्नम् उत्पादयन्ति न, तदर्थं ज्ञानं विना। द्वितीयं तस्य नामपि एवं भिन्नरूपेण अस्ति, हकीम रावत स्वयं किमपि आसीत् न, तर्हि तस्मात् वदतु। तर्हि हाँ वदतु। भवान् इच्छिष्यते, भवन्तौ इच्छिष्येते, भवन्तः इच्छिष्यते, मध्यमपुरुष त्वम् इच्छिष्यते, त्वम् इच्छिष्येते, यूयम् इच्छिष्यते, उत्तमपुरुष अहम् इच्छिष्ये, आवाम् इच्छिष्यामहे, वयम् इच्छिष्यामहे। धन्यवादः। स्वागतं ऋषिराज। मुद धातु। आम् महोदय। भवान् इच्छिष्यते, भवन्तौ इच्छिष्येते, भवत्यः भवती मोदिष्यते, भवत्यौ मोदिष्येते, भवत्यः मोदिष्यन्ते, त्वं मोदिष्यसे, त्वां मोदिष्येते, यूयं मोदिष्यध्वे, अहं मोदिष्ये, आवां मोदिष्यावहे, वयं मोदिष्यामहे। सम्यक्। नाम मध्ये मध्ये केचन जनाः एवम् आगच्छन्ति कक्षायां विघ्नम् उत्पादयितुम्, अतः बहु ज्ञात्वा एव प्रवेशं ददामि। विशाल झा, तर्हि यदि अन्यः कश्चित् आगच्छति चेत् भवन्तः कक्षायां सूचयन्तु पूर्वं न। आम् महोदय। अथवा वदतु विशाल। भवती वर्धिष्यते, भवत्यौ वर्धिष्येते, भवत्यः वर्धिष्यन्ते, मध्यम पुरुष त्वं वर्धिष्यते, युवां वर्धिष्येते, यूयं वर्धिष्यध्वे, उत्तम पुरुष अहम वर्धिष्ये, आवां वर्धिष्यावहे, वयम वर्धिष्यामहे। धन्यवाद महोदय। स्वागतं। कः अस्य अर्थं वक्तुं शक्नोति? हस्तम् उत्थापयेत्। कोऽपि अर्थं जानाति अस्य? पार्वती महोदय। वह वृद्धि को बढ़ना, वृद्धि वृद्ध बढ़ना, तर्हि कथम् अर्थः भविष्यति? एकमेकं कोऽपि। हाँ पार्वती महोदय वदतु एकवारम्। आप बढ़ोगे तो आप दोनों बढ़ोगे, आप तब बढ़ोगे, तुम बढ़ोगे, तुम दोनों बढ़ोगे, तुम सब बढ़ोगे, मैं बढ़ूंगा या की, है ना, आवाम, हाँ ये हम दोनों बढ़ेंगे, हम सब बढ़ेंगे। सम्यक् शोभनं। येन ज्ञानम् अस्ति वा नास्ति एतदर्थं पृष्टवान्। शिखा जैन पठिष्यति। भवान् भाष्यते, भाषिष्यते, भवान् भाषिष्यते। क्षमा गुरुजी, मैं शुरू से।
भाष धातु लिट्लकार। भवान भाषिष्यते, भवन्तौ भाषिष्येते, भवन्तः भाषिष्यन्ते, त्वं भाषिष्यते, युवां भाषिष्येते, यूयं भाषिष्यध्वे, अहं भाषिष्यध्वे भाषिष्ये, आवां भाषिष्यध्वे अहं भाषिष्ये, आवां भाषिष्यावहे, वयं भाषिष्यामहे। धन्यवाद। सम्यक्। चलतु अग्रे चलामः। तर्हि आराधने तं वदतु यदि आगन्तुम् इच्छति चेत् श्वः अनेन आगच्छेत् अथवा द्वितीय ऐडी माध्यमेन। यतोहि अद्य परिचयं न दत्तवान् तदा अहं बहिः कृतवान्। स्वभ्रातरं वदतु श्वः आगच्छेत् समयेन। न अधिकः विलम्बः भवति, द्वितीयं समयेन आगच्छन्तु भवन्तः। यः पठितुम् इच्छति सर्वेपि समयं जानन्ति, प्रतिदिनम् इयमेव लिङ्ग् भवति। यदि कक्षा न भवति तदा एव विलम्बः, नाम अन्यथा प्रवेशमहं 15 निमेषपूर्वमेव अत्र उद्घाटयामि। अग्रे विदुषी महोदय। आं महोदय, स्क्रीन् न दृश्यते तथा। अन्तर्जालीय समस्या भवितुं शक्नोति। दृश्यते दृश्यते। वृद्ध धातु भवान् वेत्स्यते, भवन्तौ वेत्स्येते, भवन्तः वेत्स्यन्ते, त्वं वेत्स्यसे, युवां वेत्स्येते, यूयं वेत्स्यद्वे, अहं वेत्स्ये, आवां वेत्स्यावहे, वयं वेत्स्यामहे। धन्यवाद भ्राता। तर्हि अस्य अर्थं कः जानाति? जानना। विद धातु इत्युक्ते बोलना भ्राता। अत्र विद जानता है, धातोः विद चत्वारि, शृण्वन्तु, विद धातोः अत्र चत्वारि भेदाः भवन्ति न, यथा अस्माकं वेदेपि लिखितमस्ति। तर्हि तत्र विद ज्ञाने, विद सत्तायां न, विद विचारणे। ध्वनि सम्यक् रूपेण न आगच्छति भ्राता। हरि ओम, अधुना गच्छति वा न? आं महोदय। तर्हि अत्र विद धातोः मुख्यरूपेण चत्वारः प्रकाराः सन्ति। इतोपि एकः अस्ति। तर्हि विद ज्ञाने न, नाम ज्ञानं येन भवति। तर्हि विद ज्ञाने इत्यनेनैव वेदस्य तु चत्वारः प्रकाराः तत्र नाम धातूनाम् उक्ताः। विद ज्ञाने अपि अस्ति, विद सत्तायां नाम विद्यमानता यत्र भवति। द्वितीयं भवति वित्रिलिलाभे, विद धातुः तत्रापि अस्ति। तत्र इत्युक्ते प्राप्तकरणा। द्वितीयं भवति विद विचारणे, विचार करना, मनन करना। इतोपि एकः भेदः भवति, नाम तस्य प्रयोगः न्यूनमेव भवति, विद चेतनाख्यान निवासेषु। तर्हि भवान् वेत्स्यते, अत्र विद विचारणे अस्ति न, विद विचारणे धातुः अत्र रुधादिगणीयः आत्मनेपदी सकर्मक अनिट्। तर्हि वेत्स्यते, वेत्स्येते, वेत्स्यन्ते, वेत्स्यसे, वेत्स्येथे, वेत्स्यध्वे, वेत्स्ये, वेत्स्यावहे, वेत्स्यामहे, एवं रूपाणि अस्य चलन्ति। ज्ञातवन्तः? अधुना अग्रे अजन्त इकारान्त स्त्रीलिङ्गशब्दाः। चत्वारः अर्थः पुनः एकवारं वदतु। अत्र वेदस्य यदि कश्चित् वेदं पठति, विद धातुना निर्मितः, तर्हि एकः भवति विद सत्तायां, नाम सत्ता इत्युक्ते विद्यमानता।
विदसत्तायां ज्ञातवन्तः एकं भवति विज्ञाने ज्ञानार्थे न अवगमनं समझना जानना ठीक तृतीयं भवति वित्सत्तायां नाम यत्र विद्यमानता भवति किं किम् उक्तवान् आसम् प्रथमं पुनः प्रारम्भं करोमि विज्ञाने प्रथमं विज्ञाने यत्र मनन करना या समझना द्वितीयं भवति विचारणे नाम विचार करना मनन करना चिंतनं न तत्र विचारणे तु अत्र रूपं चलति विचारणे पुनः अस्ति वित्सत्तायां यत्र विद्यमानता भवति इति सत्तायाम् अनन्तरम् अस्ति विद्लाभौ विद्रिलि लाभौ भवति किन्तु विद् धातुः एव मुख्यरूपेण अस्ति तस्य विद्रिलि इति भवति तर्हि विद् लाभे अपि इत्युक्ते प्राप्त करना रिसीव्ड न तत्रापि विद् धातु न श्रूयते हरि ओम सम्यक् रूपेण न आगच्छति ध्वनि भ्राता अस्तु इदानीम् आगच्छति इदानीं गच्छति कदा न आगच्छति ओ नाम अन्तर्जालीय समस्या भवितुं शक्नोति यतोहि बहिः अस्मि अहं नाम अन्यत्र दृश्यते तु अत्र सम्यक् एव अन्तर्जालः चलतु मध्ये आगच्छति भ्राता हाँ तर्हि एका लिखन्तु विज्ञाने पुनः अस्ति लिखितवन्तः वित्सत्तायां विचार करना आं महोदय पुनः लिखन्तु वित्सत्तायाम् इत्युक्ते विद्यमानता भवन्तः लेखनीम् अपि स्वीकृत्य उपविशन्तु न यदि एतद् द्वितीयं यत् रूपाणि पठन्ति एतत् सर्वम् एकस्मिन् पृष्ठे लिखन्तु लेखने किं भवति लिखित्वा शीघ्रं स्मरणं भवति न अतः यदि लिखन्ति चेत् स्मरणे भविष्यति अन्यथा अत्र यथा अत्र पठन्ति दृष्ट्वा तु पठितुं शक्नुवन्ति वक्तुं शक्नुवन्ति अनन्तरं विस्मरिष्यन्ति अतः स्य ज्ञानम् आवश्यकम् तृतीयमस्ति विद् इत्युक्ते विद्रिलि लाभे विद् धातुः एव अस्ति तत्र प्राप्त करना न प्राप्तिः कस्यापि यदि नाम लाभः इत्युक्ते प्राप्तिरेव तु भवति तस्मात् 10 रूप्यकं दत्तवान् 11 प्राप्तवान् तन् एक रूप्यकस्य लाभः न तु तदेव लाभः इत्युक्ते प्राप्त करना प्राप्तिः अन्तिमरूपेण अस्ति विद् विचारणे विद् विचारणे नाम विचारः नाम मननं कोऽपि चिन्तनं करोति मननं करोति विचारणं करोति न तत्र सर्वत्र अस्य धातोः प्रयोगः भवति तर्हि अत्र किमस्ति अत्र विद् विचारणे एव अस्ति भवान् वेत्स्यते आप विचार करेंगे आप चिंतन करेंगे न तर्हि यथा भवती अस्मिन् विषये वेत्स्यते आप इस विषय में चिंतन करेंगी यू विल थिंक तर्हि चलामः अग्रे अजन्त इकारान्त स्त्रीलिंग शब्दाः गतदिवसे वयम् आकारान्त ईकारान्त स्त्रीलिंग शब्दानां विषये वाक्यानि पठितवन्तः अद्य पुनः अग्रे इकारान्त स्त्रीलिंग शब्दाः पठिष्यामः यथा जन्मभूमिः मूर्तिः कृतिः पंक्तिः छदिः संस्कृतिः प्रीतिः युवतिः अत्र पश्यन्तु युवती हिन्द्यां भवति किं युवती न संस्कृते भवति युवतिः
स्त्री प्रत्यये प्रत्ययं ये पठन्ति ते जानन्ति। यूनस्ति इति सूत्रेण युवतिः इति भवति। नीतिः, भक्तिः, स्तुतिः, बुद्धिः, रात्रिः, त्रुटिः, कुटिः, वेणिः, तिथिः। अत्र किमस्ति, कुत्रचित् सूत्रानुसारं दीर्घ इकारान्तम् अपि भवति विकल्पत्वेन। यथा रात्रिः अस्ति, विकल्पेन रात्रि अपि भवति दीर्घ इकारान्तः। अतः कश्चित् लिखति शुभरात्रिः तदापि सम्यक्, कश्चित् लिखति शुभरात्रि तथापि सम्यक् एव अस्ति, न अशुद्धं नास्ति। सः अनवधानवशात् अपि लिखति तथापि सम्यक् अस्ति चेत् सम्यक् एव अस्ति, न? नाम यदि उत्तमं शुभरात्रि त्रि दीर्घ इकारः भवतु अथवा ह्रस्व इकारः तु अत्र दत्तमेव अस्ति। दीर्घ इकारः ईकारान्तः अपि भवति, ईकारः भवति नाम बडि इ, न? तदपि सम्यक् एव अस्ति, अशुद्धं नास्ति व्याकरणानुसारम्, न? एवमेव तत्र दत्तानि सन्ति, कुत्र कुत्र इकारान्तः ईकारान्तः द्वयमपि भवति। तर्हि वयम् एतस्य रूपं पठामः। यथा तत्र आसीत् पुल्लिङ्गे मुनिः, मुनी, मुनयः, न? तथैव अत्रापि अस्ति मतिः, मती, मतयः, जन्मभूमि, जन्मभूमि, जन्मभूमयः। तर्हि कश्चित् पठेत्। मृडालिनी महोदय भवती एव पठतु। मूर्तिः, मूर्ति, मूर्तयः, कृतिः, कृति, कृतयः। सम्यक्। पार्वती महोदय। शीघ्रं शीघ्रं वदन्तु पार्वती महोदय। पंक्ति, पंक्तयः, संस्कृतिः, संस्कृति, संस्कृतयः। विशाल झा। हाँ महोदय। प्रीतिः, प्रीति, प्रीतयः, वेणी, वेणी, वेणयः। शिक्षा जैन। महोदय शिखा जैन। शिक्षा जैन अपि अस्ति यत्र। भवती शिखा जैन अस्ति, यत्र भवत्याः उपरि एका शिक्षा जैन अपि अस्ति, न? भवतु, भवती एव वदतु, शिखा एव वदेत्, अनन्तरं वदिष्यति शिक्षा। वदतु शिखे। वदतु। हाँ, शिक्षा भवती एव वदतु तर्हि, अग्रे चलतु। अहं वदामि। तिथिः, तिथि, तिथयः। बुद्धिः, बुद्धि, बुद्धयः। कुटिः, कुटी, कुटयः। इतोपि चलतु। अग्रे पश्यामः। वाक्यं भविष्यति चेत् वदामः, अन्यथा अस्ति एव। इकारान्तशब्दानां वाक्यप्रयोगः। यथा भारतम् अस्माकं जन्मभूमिः। तर्हि एवमेव भवन्तः अत्र यत् लिखितमस्ति तदपि वक्तुं शक्नुवन्ति, द्वितीयम् अपि निर्माणं कृत्वा वक्तुं शक्नुवन्ति। तर्हि हस्तम् उत्थापयन्तु, कः वदिष्यति? विदुषी महोदय। अहं भ्राता। गृहस्य उपरि छदिः अस्ति। सम्यक्। पार्वती महोदय। एषा बुद्धस्य
मूर्तिः आदित्यः महोदय संस्कृतिः प्रसरति संस्कृतिः प्रसरति इतोपि शिखा वदतु भवती अपि वदतु भारतम् अस्माकं जन्मभूमिः वदतु आराधने महोदय छात्राणां पंक्तिः अस्ति विद्यालये छात्राणां पंक्तिः अस्ति मृणालिनी महोदय प्रीतिः वर्धते प्रीतिः मूर्तिः विराजते पर्याप्तम् एकमेव वाक्यं पर्याप्तं नवीनं वक्तुम् इच्छन्ति चेत् वक्तुं शक्नुवन्ति अभिलाषा महोदय जी महोदय महाभारतं व्यासस्य कृतिः अस्ति रेखा तिवारी गुरुजी एता बुद्धस्य मूर्तयः सन्ति एषा न तर्हि भविष्यति किम् एषा वदति चेत् मूर्तिः एषा मूर्तिः एताः मूर्तयः एताः बुद्धस्य मूर्तयः सन्ति मूर्तयः सन्ति एताः बुद्धस्य मूर्तयः सन्ति तर्हि अन्तिमरूपेण वदिष्यति शिक्षा जैन युवतिः मन्दिरात् गृहं गतवती चलतु धापु चौधरी अपि हस्तमुत्थापितवती वदतु धापु महोदय मन्दिरस्य अन्तः मूर्तिः अस्ति अस्तु मन्दिरस्य अन्तः मूर्तिः ईकारान्त स्त्रीलिङ्गशब्दाः यथा नदी देवी राजधानी पुत्री पत्नी वाणी नगरी जननी शालिनी मालिनी दूरवाणी इत्यादिकं भवति तर्हि नदी नद्यौ नद्यः देवी देव्यौ देव्यः कश्चित् एकः पठेत् अहं पठामि भ्राता रेखा तिवारी आं गुरु नदी नद्यौ नद्यः देवी देव्यौ देव्यः राजधानी राजधान्यौ राजधान्यः पुत्री पुत्र्यौ पुत्र्यः पत्नी पत्न्यौ पत्न्यः वाणी वाण्यौ वाण्यः दूरवाणी दूरवाण्यौ दूरवाण्यः नगरी नगर्यौ नगर्यः जननी जनन्यौ जनन्यः धन्यवादः सम्यक् यत्र वाक्यं न दत्तमस्ति तर्हि वयमेव निर्मीय वाक्यं वदामः न प्रयागे गंगा नदी प्रवहति सरस्वती देवी अस्ति उत्तर प्रदेशस्य राजधानी लखनऊ अस्ति न एवमेव वाक्यं वक्तव्यम् मम पुत्र्यौ सह शोभनम रेखा तिवारी मथुरा नगर्यां यमुना नदी प्रवहति पार्वती पांडेया पांडे संस्कृते पांडेया एव हाँ ओ धन्यवाद प्रयागराजे यमुना
गंगा नद्यौ प्रवहतः प्रवहत सम्यक् प्रवहति प्रवहतः प्रवहन्ति तर्हि नदी नद्यौ नद्यौ प्रवहतः यदि सरस्वतीमपि योजयामः चेत् प्रयागराजे गंगा नदी सरस्वती च नद्यः प्रवहन्ति प्रवहन्ति सम्यक् विदुषी महोदय अस्तु भ्राता मम वाणी मधुरम् अस्ति वाणी मधुरा वाणी अस्ति न अस्य विशेषणं वदति चेत् मधुरा न अत्र गुणवाचकं विशेषणं संख्यावाचकं विशेषणं सर्वनामवाचकं विशेषणं भवति अत्र गुणवाचकम् अस्ति यतः विशेष विशेषणं शिखा जैन भारते बह्व्यः नद्याः सन्ति भारते बह्व्यः नद्याः सन्ति शोभनम् शिखा जैन सीता रामस्य पत्नी अस्ति सीता रामस्य पत्नी अस्ति उत्तमं पत्नी जाता उकारान्त स्त्रीलिंग शब्दानां वाक्यानि पठिष्यामः यथा तनुः तनु तनवः रज्जुः रज्जु रज्जवः चंचुः चंचु चंचवः भ्रूः भ्रुवौ भ्रुवः श्वश्रुः श्वश्रौ श्वश्रुवः वधूः वध्वौ वध्वः अब इदानीं वाक्यं वदिष्यामः अत्र पश्यन्तु यथा चमूः मध्ये ऊकारान्तः अस्ति अत्र उकारान्तः ऊकारान्तः द्वेपि नाम रूपे स्तः तर्हि यथा भ्राता एक प्रश्न अस्ति तो उकारः अपि अस्ति दीर्घः अपि अस्ति अत्र ह्रस्व उकारस्य रूपं भिन्नं चलति दीर्घ उकारस्य रूपं भिन्नं चलति यथा अत्र पश्यतु आकारान्तः नाम ईकारान्तरूपं पठितवती वा न मति मति मतयः न बुद्धि बुद्धि बुद्धयः अत्र इकारान्तं पठितवती स्त्रीलिङ्गम् अनन्तरम् ईकारान्त स्त्रीलिङ्गं दीर्घ इकारान्तम् अभवत् वा न तथैव उकारान्तस्यपि रूपं चलति न तनुः रज्जुः रेणुः चंचुः एते उकारान्तस्य रूपाणि सन्ति इतोपि चमूः वधूः भ्रूः भूः श्वश्रुः इत्यादिकं दीर्घ उकारान्त रूपाणि सन्ति यतवती अवगमनम् अभवत् वा न भवताम् भ्राता एक प्रश्न अस्ति जैसे इसमें दिखाया है जैसे रज्जू का रज्जू हो गया द्विवचन में ये हमें कैसे पता चलेगा किसमें व को जोड़ना है जैसे चमू का चंबऊ है तो वह किसमें जोड़ना है वो कैसे द्विवचन में वह कहाँ जोड़ना है वो कैसे पता चलेगा अत्र किमस्ति व्याकरणं पठिष्यति तदा यत्र आदेशः यत् भवति तदनुगुणं तेनैव ज्ञानं भवति तस्य न यथा गुरु गुरु गुरवः न सामान्य रूपेण तत्रापि अस्ति पुल्लिंगे अपि स्त्रीलिंगे अपि तनुः तनु तनवः तर्हि व्याकरणे यदा एतत् सर्वं पठिष्यति नाम तृतीये स्तरे यदि भविष्यति तदा इदानीं तु निर्माणं तृतीय स्तर तो शुरू हो गई ना भ्राता भविष्यति किन्तु इदानीं नाम न जातम् अस्ति किसी ने बताया 9 से 11 शुरू हो गई है तर्हि क्या महोदया कौन सी बात बताई लिंक तो कुछ आया नहीं है तृतीय स्तर वाला तृतीय स्तरस्य विषये तु इदानीं मम पार्श्वेपि ज्ञानं नास्ति मन्ये कश्चित् स्वयमेव पाठयति संस्थानपक्षतः तु इदानीं न आरब्धा चेत् मम संज्ञाने नास्ति अच्छा मैं पूछ के बताती हूँ भ्राता तर्हि अत्र वकारस्य
उकारान्ते इति पश्यन्तु, वकारः आदेशः भवति, एतदेव केवलं स्मरन्तु। यतोहि आरम्भिके स्तरे रूपाणि इतोपि सर्वं सरलं संस्कृतम् अस्ति, यतः तेषाम् अवगमनं नाम सम्यक् प्रकारेण भवेत्। ये बालाः अपि पठन्ति तर्हि सूत्रादिकानां पाठनं भविष्यति चेत् ते पठितुं न शक्नुवन्ति। तर्हि भवतु नाम सुभाषितं पठित्वा वयं विरमामः। तर्हि कः पठिष्यति अद्यतनं सुभाषितं? हस्तम् उत्थापयेत्। शिक्षा नायक। आम महोदय। काकः कृष्णा पिका कृष्णा गोवेदा पिका कायो वसंत समये प्राप्ते काकः काकः पिका पिकः। अस्तु, मृडालिनी महोदय। काक कृष्ण पिक कृष्ण को भेदः पिक काकयोः वसंत समये प्राप्ते काक काकः पिक पिकः। सम्यक्, शोभनं। श्रुतवती वा न? नाम अत्र अष्टवर्णात् परं विरामः भवति। काकः कृष्णः पिकः कृष्णः, विरामानां किञ्चित् स्थगनं कुर्वन्तु। श्वासं स्वीकर्तुम् इच्छन्ति चेत् श्वासं स्वीकुर्वन्तु, अनन्तरम् अग्रे। काकः कृष्णः पिकः कृष्णः उभेदः पिककाकयोः वसन्तसमये प्राप्ते काकः काकः पिकः पिकः। वो भारतीय काका अनुष्टुप छंद है। गुरुजी, भारतीय ऐकता साधकं सुभाषितं ये गीतं गीतम् अस्ति, तत्र PDF तु प्रेषयिष्यामि समूहेन, पश्यन्तु। चलन्तु, अस्य अर्थं कुत्रतः प्राप्यते? एतत् गीतमस्ति मन्ये वाट्सएप गणे लिखतु। आमां, वाट्सएप समूहः अस्ति, यत्र तत्रैव प्रेषयिष्यामि। भारतीयैकता साधकं PDF मध्ये अस्ति, मिलिष्यति। चलतु, भावार्थं पठामि। अस्य दर्शने काकस्य वर्णः कृष्णः भवति, पिकस्य वर्णः अपि कृष्णः एव भवति। तर्हि द्वयोर्मध्ये भेदः कः? तयोः गुणानुसारं द्वयोर्मध्ये भेदः ज्ञायते। यतोहि वसन्तसमये प्राप्ते यदा तौ ध्वनिं कुरुतः तदा द्वयोः ध्वनिः भिन्ना भवति न? अत एव नाम यदा वसन्तकालः आगच्छति तदैव ज्ञानं भवति कः काकः अस्ति, कः काकः अस्ति, कः पिकः अस्ति। अतः एतेनैव वयं ज्ञानं प्राप्तुं शक्नुमः। चलन्तु, तर्हि शान्तिमन्त्रम् उक्त्वा विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः, पुनर्मिलामः। नमो नमः। धन्यवाद प्रार्थना। नमो नमः। नमो नमः। नमो नमः सर। नमो नमः। नमो नमः गुरुजी। नमो नमः सर्वेभ्यः नमो नमः। कोऽपि प्रश्नः कस्यापि? प्रश्नः तु नास्ति न कस्यापि? अस्तु, तर्हि वयं विरमामः।